जय श्रीराम। यश्च मद्भवनं श्रेष्ठं यश्च मद्भवनं श्रेष्ठं साशोकावनिकं महत् साशोकावनिकं महत् मुक्तावैडूर्यसंकीर्णं मुक्तावैडूर्यसंकीर्णं सुग्रीवाय निवेदय सुग्रीवाय निवेदय यश्च मद्भवनं श्रेष्ठं साशोकवनिकं महत् यश्च मद्भवनं श्रेष्ठं साशोकवनिकं महत् मुक्तावैडूर्यसंकीर्णं सुग्रीवाय निवेदय मुक्तावैडूर्यसंकीर्णं सुग्रीवाय निवेदय यश्च मद्भवनं श्रेष्ठं साशोकवनिकं महत् मुक्तावैडूर्यसंकीर्णं सुग्रीवाय निवेदय। तस्य तद्वचनं श्रुत्वा भरतः सत्यविक्रमः पाणौ गृहीत्वा सुग्रीवं प्रविवेशतमालयं तस्य तद्वचनं श्रुत्वा भरतः सत्यविक्रमः पाणौ गृहीत्वा सुग्रीवं प्रविवेशतमालयं तस्य तद्वचनं श्रुत्वा भरतः सत्यविक्रमः पाणौ गृहीत्वा सुग्रीवं प्रविवेशतमालयम् ततस्तैलप्रदीपांश्च पर्यङ्कास्तरणानि च गृहीत्वा विवुषुः क्षिप्रं शत्रुघ्नेन प्रचोदिताः ततस्तैलप्रदीपांश्च पर्यङ्कास्तरणानि च गृहीत्वा विवुषुः क्षिप्रं शत्रुघ्नेन प्रचोदिताः ततस्तैलप्रदीपांश्च पर्यङ्कास्तरणानि च गृहीत्वा विवुषुः क्षिप्रं शत्रुघ्नेन प्रचोदिताः। उवाच च महातेजाः सुग्रीवं राघवानुजः अभिषेकाय रामस्य दूतानाज्ञापय प्रभो। उवाच च महातेजाः सुग्रीवं राघवानुजः अभिषेकाय रामस्य दूतानाज्ञापय प्रभो। उवाच च महातेजाः सुग्रीवं राघवानुजः अभिषेकाय रामस्य दूतानाज्ञापय प्रभो। सौवर्णान् वानरेन्द्राणां चतुर्णां चतुरो घटान् ददौ क्षिप्रं स सुग्रीवः सर्वरत्नविभूषितान् सौवर्णान् वानरेन्द्राणां चतुर्णां चतुरो घटान् ददौ क्षिप्रं स सुग्रीवः सर्वरत्नविभूषितान्
ददौ क्षिप्रं स सुग्रीवः सर्वरत्नविभूषितान् सौवर्णान् वानरेन्द्राणां चतुर्णां चतुरो घटान् ददौ क्षिप्रं स सुग्रीवः सर्वरत्नविभूषितान्